शरीरस्य च वैद्यकेन यो अपाकरोत् तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। इदानीं पर्यन्तं वयं समाधिपादं, साधनपादं, विभूतिपादम् इति अवलोकितवन्तः। कैवल्यपादस्य आरम्भः। तत्र आरम्भे भवति जन्म औषधि मंत्र तपः समाधिजाः सिद्धयः। सिद्धयः सन्ति। तत्र कारणमस्ति जन्म। जन्मना एव काचन सिद्धयः भवन्ति। यथा पूर्वजन्मना यत् कार्यं कृतमस्ति विदेह प्रकृतिलया तादृशाः योगिनः तेषां वर्णनं कृतं। तेषां तु जन्मना एव योगमार्गे प्रवृत्ति भवति। तादृशी औषधि माध्यमेन अपि सिद्धया भवन्ति। कायकल्प इत्यादिकं कुर्वन्ति जना। मन्त्रैः भवन्ति, तपसा भवन्ति, समाध्या भवन्ति। एतत् उक्तम्। अनन्तरं तत्र ध्यानजम् अनाशयं चित्तं यत् भवति। ध्यानजं चित्तं सर्वत्र चित्तस्य काचित् स्थितिः भवति। अन्यत्र तु सिद्धि भवति, परन्तु चित्तस्य स्थितिः अनाशय स्थितिः न भवति। यदा ध्यानजः सिद्धया समाधिजः सिद्धया भवन्ति तदा चित्तम् अनाशयं भवति। कथम् अनाशयं नाम किं तदा वदति। योगिनां कर्म अशुक्ल अकृष्णं भवति। अन्येषां तु त्रिविधम् अस्ति। शुक्लकर्म, कृष्णकर्म, शुक्लकृष्ण मिश्रितं कर्म अन्येषाम् अस्ति। नाम पुण्यकर्म अस्ति, पापकर्म अस्ति, मिश्रितं कर्म अस्ति। योगिनां कर्माणि तु अशुक्लकृष्णानि सन्ति। तत्र पापपुण्यरहितम् अस्ति। यदा अन्येषां कर्माणि भवन्ति तदा तद्विपाकानुगुणानामेव तेषां फलं भवति। अनन्तरं वासनानाम् अभिव्यक्ति भवति। यादृशं कर्म भवति तादृशः तस्य विपाकः भवति। यदा तत्सर्वं वासनारूपेण अस्माकम् आशयरूपेण चित्ते स्थितं भवति। यदा उचितः कालः तस्य कृते प्रकटीकरणस्य कालः अस्ति तदा एव वासनानाम् अभिव्यक्तिः भवति। कथं विपाकानुगुणानामेव। शुक्लं तर्हि तादृशी, कृष्णं चेत् तादृशम्। एतः वासनाः समाप्ताः न भवन्ति। ये संस्काराः सन्ति कर्मणां ते तु निरन्तररूपेण तिष्ठन्ति। जाति देश काल व्यवधानं तत्र नास्ति। यदा आनन्तर्यम् अपि अस्ति, मध्ये अन्य जन्म अभवत् तदा पूर्वजन्मनः वासनाः समाप्ताः न भवन्ति। यदा भिन्न स्थाने जन्म अभवत् तदापि वासनाः समाप्ताः न भवति। महान् कालः अतीतः मध्ये तदापि वासनाः समाप्ताः न भवन्ति। एताः वासनाः तु तिष्ठन्ति एव। एवं तासाम् आनित्वं चाशिशो अनादित्वं चाशिशो नित्यत्वात्। आशिः नित्या भवति। सर्वदा जीवस्य इच्छा भवति मम अस्तित्वं भवेत् एव। मम अस्तित्वं समाप्तं भवेत् इति कश्चित् अपि न इच्छति। सर्वे अपि स्व अस्तित्वम् इच्छन्ति। जीवितस्य इच्छा सर्वदा भवति। तस्मात् वासना अपि वासनाः अनादिकालतः सन्ति। तासाम् अनादित्वम् अस्ति। अनादित्वं नाम यदा आरभ्य जन्म मरणस्य क्रमः अस्माकम् आरब्धः अस्ति तदा आरभ्य। तदा वासनानां संग्रहः कुत्र भवति? एतद्वत् हेतु फल आश्रय आलम्बनैः संगृहीतत्वात्। एतेषां वासनानां संग्रहः भवति। तत्र कारणमस्ति हेतुः।
तत्र भवति हेतु नाम अविद्या अस्मिता राग द्वेष अभिनिवेशाः सन्ति तेषां कारणतः वासनानां संग्रहः भवति। फलं यदा फलस्य कालः आगच्छति तर्हि वयं वासनानाम् अनुगुणं कर्म कुर्मः। जाति आयु भोग रूपेण फलं भवति, पुनः कर्माणि कुर्मः, पुनः नूतनः वासना निर्मिता भवति। आश्रयः यावत् पर्यन्तं चित्तस्य स्थितिः अस्ति, चित्तं नाम वासनानाम् आश्रयस्थलम् अस्ति, तावत् पर्यन्तं वासनाः तिष्ठन्ति एव। आलम्बनं यदा प्रत्यक्षतया विषयः दृश्यते, इन्द्रियाणां विषयैः सह संयोगः भवति, तदा विषयाणाम् आलम्बनं कुर्वन्ति, तदा ताः वासनाः प्रकटीभवन्ति, क्रियान्विताः भवन्ति। एवम् उक्तं हेतु फल आश्रय आलम्बनैः संगृहीताः भवन्ति एताः वासनाः। तस्मात् येषाम् अभावे तदभावः। यदा हेतु फल आश्रय आलम्बनस्य च अभावः भवति तदा वासनानामपि अभावः भवति। अनन्तरम् अत्र चित्तस्य स्वरूपविषये किञ्चित् उक्तमस्ति, तद्विषयकं किञ्चित् विशिष्टमस्ति। कतिचन अन्ये वादाः अपि सन्ति, यथा यदि वासनाः सन्ति तदा चित्ते तस्य आश्रय, चित्तं तस्य आश्रयः अस्ति, वासनानाम् आश्रयः चित्तम् अस्ति। तदा यदा चित्तम् अस्ति तदा एव संसारः अस्ति वा, वासनानां प्रकटीकरणं तदैव अस्ति। यत् एवं तस्य कथं स्पष्टता भवति इति विषये केचन वादाः अत्र वर्णिताः सन्ति। ज्ञाता ज्ञातं भवति। चित्तस्य यदा उपरागः भवति तदा वस्तुनः ज्ञानं भवति। वस्तु तु अस्ति एव, परन्तु बहुवारम् अस्माकं तत्र अवधानं न भवति, तर्हि अस्माकं कृते तद् वस्तु अज्ञातं भवति। यदा तत्र उपरागः भवति तदा तस्य वस्तुनः ज्ञानं भवति। परन्तु अस्ति सदा ज्ञाताश्चित्तवृत्तयस्तत्प्रभोः पुरुषस्य परिणामित्वात्। तस्य प्रभु यः अस्ति स्वामी पुरुषः, तस्य कृते चित्तस्य सर्वाः अपि वृत्तयः ज्ञाताः भवन्ति। वृत्तिसहितं चित्तस्य च ज्ञानं तस्य भवति। कथम? तस्य अपरिणामित्वात्। तस्य परिणमनं नास्ति, अन्येषां परिणमनम् अस्ति। न तत्स्वाभासं दृश्यत्वात्। चित्तम् आत्मानं न भासयति, आत्मानं न जानाति, कस्मात् चित्तम् अपि दृश्यमेव अस्ति। तदपि प्रकृतेः गुणानाम् एव परिणमनम् अस्ति, तस्मात् जडत्वं तत्र अस्ति। तस्मात् आत्मानं स ज्ञातुं न शक्नोति इति। द्वितीयमपि कारणमस्ति, एकसमये च उभयानवधारणम्। द्वयोः अवधारणम् एकसमये भवितुं न शक्नोति। सः बाह्यम् अपि सर्वं पश्यति, आत्मनः अपि प्रकाशनं कुर्यात् इति न शक्यते। तदा कश्चित् वादः अन्य भवति, क्षणिकवादः। यदा अस्तु चित्तं नास्ति, तत्रापि परिणमनं जायमानम् अस्ति, चित्ते अपि परिणामः अस्ति, तदा एतत् गत क्षणस्य चित्तम् अस्ति, तस्य परिणामः एतत् क्षणस्य चित्तम् अस्ति। तस्मात् यदि तत् वयम् अङ्गीकुर्मः तदा वदति एतत् अपि न। कस्मात् न? तेन अपरं चित्तं पूर्वचित्तं ज्ञास्यति, पुनः तृतीयं चित्तं द्वितीयं ज्ञास्यति। तेन किमस्ति? बुद्धिबुद्धे अतिप्रसङ्गः। तदा अतिप्रसङ्गः भविष्यति। अन्तिमं चित्तं यत् अस्ति तर्हि तस्य पार्श्वे तु सर्वदा कं यास्यति सः। तथा च स्मृतिसङ्करः अपि भविष्यति, तस्य स्मृति परस्परं सङ्करिता भविष्यति, एवं सङ्करः भविष्यति।
तस्मात् एतत् चिन्तनमपि सम्यक् नास्ति। एतत् दर्शितं यत् चित्तस्य सत्ता पृथक् अस्ति, दृश्यस्य पृथक् अस्ति, तथा च आत्मनः सत्ता पृथक् अस्ति। चित्तं तु दृश्यमपि नास्ति, तत्र ग्राह्यम् अपि यत् भवति बाह्यकरणम् अस्ति तदपि नास्ति, परन्तु आत्मतत्त्वम् अपि तत् नास्ति। अग्रे वदति एतयोः संक्रमणं नास्ति, भिन्न भिन्न पृथक् पृथक् अस्ति। चिति शक्ति तथा च चित्तम् एतेषां भेदः अस्ति, पृथक् पृथक् अस्ति, परन्तु वयम् एकाकारम् एव पश्यामः। चित्ते सर्वविध उपरागः भवति। पूर्वमपि चित्रे वयं दृष्टवन्तः, तत्र दृश्यस्य उपरागः भवति, ग्राह्यस्य ग्रहणस्य च उपरागः भवति, तथा च आत्मतत्त्वस्यापि उपरागः भवति। तस्मात् चित्तं सर्वार्थं भवति। यदा निर्मलता भवति, वृत्तिरहितता भवति, तदा सर्वस्य उपरागः तत्र भवति। तस्मात् सर्वं तत्र उपरक्तं भवति। यद्यपि असंख्येय वासनाभिश्चित्रं भवति, तथापि संहत्यकारित्वात् चित्तं तु परार्थम् अस्ति। अन्येषां कृते एव तस्य प्रयोजनम् अस्ति। तस्मात् तदपि संहत्यकारितम् अस्ति। संहत्य नाम त्रयाणां गुणानां संघातः अस्ति। चित्तं सत्त्व रजस्तमसः संघातः अस्ति। तस्मात् संघटितम् अस्ति। स्वस्य कृते नास्ति, लोके स्वस्य कृते एव संघटितं तत् सर्वं न दृश्यते, परार्थम् एव अस्ति चित्तम्। एतावत् उक्त्वा वयं दृष्टवन्तः यत् चित्तस्य स्थितिः पृथक् अस्ति, आत्मा तु पृथक् अस्ति। सिद्धान्तरूपेण योगदर्शने एतावत् सर्वम् उक्तम्। अनन्तरं वदति विशेषदर्शिनः आत्मभाव भावना विनिवृत्तिः। एतत् सर्वं वयम् इतः पूर्वं यत्किमपि अवगच्छामः तत् सर्वं तु सैद्धान्तिकम् अस्ति। तथापि योगिनः एषा भावना तु भवति एव यत् आत्मविषयकं ज्ञानं भवेत्। आत्मज्ञानं भवेत्, अहं कः अस्मि, मम वास्तविकं रूपं किम् अस्ति, एतस्य अनुभूति तु न जाता। तदवति विशेषदर्शिनः तो एषा भावना निवृत्ता भवति। योगमार्गेण यः अग्रे प्रवृत्ता अस्ति, निर्विचार समाधे वैशारद्यं तेन प्राप्तम् अस्ति, तदा आत्मभाव भावना तस्य निवृत्ता भवति। सः तदा जानाति यत् मम वास्तविकं स्वरूपं किम्। तादृशः विशेषदर्शी अस्ति, तस्य एषा स्थितिः भवति। यदा एषा स्थितिः भवति तदा चित्तं कीदृशं भवति, विवेकनिम्नं, कैवल्य प्राग्भारं, कैवल्यस्य दिशि तस्य नति भवति, तादृशं चित्तं भवति। यतोहि तस्य स्पष्टता अभवत् ग्राह्य विषयेषु अपि, अथ च स्वस्य विषये अपि आत्मना विषये तु आत्मदर्शिनः ज्ञानं जातं। तस्मिन् काले विशेषदर्शिनः चित्तं विवेकनिम्नं भवति, कैवल्य प्रागभारं भवति। कैवल्यस्य दिशि तस्य नमनं भवति। तुलायाः यथा एकपक्षस्य नमनं भवति, तादृशं तस्य चित्तं भवति। तदापि तच्छिद्रेषु प्रत्ययान्तराणि भवन्ति संस्कारेभ्यः। कदाचित् संस्काराः पुनः जागृताः भवन्ति। तदा यदा तस्मिन् काले विवेकनिम्नकाले अपि यदि मध्ये मध्ये छिद्राणि भवन्ति, अनवधानं भवति, तदा ते संस्काराः पुनः उद्बुद्धाः भवन्ति। हानमेषां क्लेशवदुक्तम्। एतेषामपि हानं क्लेशवत् अस्ति, क्लेशवत् उक्तम् अस्ति। पूर्वं क्लेशानां हानं कथं करणीयमस्ति
तादृशम् एतेषामपि हानम् उक्तं विवेकख्याति द्वारा। विवेकख्याति माध्यमेनैव क्लेशानां हानं भवति। एतेषामपि तथैव क्लेशवत् उक्तमस्ति विवेकख्यात्या। अनन्तरं प्रसंख्यानम् अपि प्रसंख्यानं नाम यदा सर्वविधसिद्धयः प्राप्ताः विवेकख्याति प्राप्ताः समाधेः उन्नता स्थितिः प्राप्ता तदा सर्वाः सिद्धयः आगताः। तस्मिन् समये अपि कदाचित् पुनः अभिमानं न भवेत्। कुसीद इति शब्दस्य अत्र उल्लेखः कृतः अस्ति। यदा धनं दत्वा तस्य वृद्धिरूपेण धनं स्वीकरोति तस्य नाम कुसीदः। तथैव अस्माकं सिद्धिरूपेण सिद्धीनाम् उपयोगेन तत्र तेन माध्यमेन वयं किमपि सांसारिकम् इच्छामः प्राप्तिं तस्य नाम कुसीदः। तथा प्रसंख्याने यदि अकुसीदः भवति सः तादृश प्रसंख्यान अकुसीदस्य सर्वथा अकुसीदा तस्य इच्छा तत्र नास्ति इदानीं तदा विवेकख्याति भवति तस्य। तदा तस्य धर्ममेघः समाधि भवति। सा समाधि स्थिति धर्ममेघः तदा निरन्तर्येण सा एकस्यां स्थितौ भवति। ततः क्लेश कर्म निवृत्ति। यदा धर्ममेघ समाधि भवति तदा क्लेशानां तथा च कर्मणां निवृत्ति भवति। क्लेशानां निवृत्ति भवति अथ च नूतन कर्मणामपि निवृत्ति भवति। तदा सर्ववर्णमलापेतस्य ज्ञानस्यानन्त्यात् ज्ञेयम् अल्पम्। तदा ज्ञानं तु अनन्तं भवति। तस्मात् सर्वाणि आवरणानि मलस्य यानि सन्ति मलानि सन्ति सर्वाणि आवरणरूपेण तानि अपेतानि भवन्ति। तदा ज्ञानम् अनन्तं भवति। तदा ज्ञेयम् अतीव अल्पं भवति। यत्किमपि ज्ञेयम् अस्ति समीचीनम् एतत् ते अस्ति एतत् वयं ज्ञातवन्तः इति भवति। तस्य विषये बहु जिज्ञासा अपि अवशिष्टा न भवति। अनन्तरं तस्मिन् समये कृतार्थानां गुणानां परिणाम क्रम समाप्ति भवति। गुणानां कृतार्थानां गुणानां माध्यमेन यत्किमपि प्राप्तव्यम् आसीत् तत् सर्वं प्राप्तं गुणनाम्नां चित्तस्य। तदा तेषां परिणाम क्रम समाप्तिः भवति। इदानीं तेषां परिणाम क्रम समाप्तः। एषापि कश्चित् क्रमः शब्दः उपरि आगतः। तत्तु क्षणप्रतियोगी अस्ति। प्रतिक्षणं तत्र परिवर्तनं परिणमनं जायमानम् अस्ति। तस्य तु अन्तिमे समये ज्ञानं भवति कियत् परिणमनं जातं तदा तादृशम् अपरान्तनिर्ग्राह्यः भवति सः क्रमः। वयं क्रमम् एकस्मिन् क्षणे ज्ञातुं न शक्नुमः। यथा मम वयसि इदानीम् अग्रिमे क्षणे कियत् परिवर्तनम् आगतं मम शरीरे कियत् परिवर्तनम् आगतम् इति ज्ञातुं न शक्नुमः। किञ्चित् यदा वयं पर्याप्तकालानन्तरं 5 वर्षानन्तरं तदा ज्ञातुं शक्नुमः। तादृशमस्ति। यदा स परिणामक्रमः समाप्तः भवति तदा तस्य ज्ञानं भवति। अनन्तरं वदति इदानीं गुणानां कार्यं तु समाप्तं पुरुषार्थं तेषां समाप्तं पुरुषार्थशून्यानां गुणानां। तदा तेषां प्रतिप्रसवः यस्मात् स्थानात् ते उत्पन्नाः सन्ति तत्रैव प्रतिप्रेषणं तेषां। कुतः उत्पन्नाः? अस्माकं चित्तं तु महत्तत्त्वस्य रूपमस्ति। ततः तत्र तु त्रयाणां गुणानां प्रकटीकरणं जातम् एकप्रकारेण। तत्र तेषां प्रतिप्रसवः कारणीयः कुत्र? प्रकृतौ मूलप्रकृतौ। तदा यदा पुरुषार्थं तेषां समाप्तं गुणानाम् इदानीं किमपि कार्यम् अवशिष्टं नास्ति तदा गुणानां प्रतिप्रसवः भवति। सा एव स्थितिः चितिशक्तेः स्वरूपप्रतिष्ठा अस्ति। चितिशक्ति नाम अस्माकं आत्मा अस्ति। तस्य तदा स्वरूपे प्रतिष्ठा भवति। यथा आरम्भे उक्तम् अस्ति तदा द्रष्टु स्वरूपे अवस्थानम्। सा स्थितिः
आगता ता गुणानां तु प्रतिप्रसारः जाता चिति शक्ति स्वस्य रूपे स्थिता जाता अस्ति स्वरूप प्रतिष्ठा जाता चिति शक्तेः तस्याः स्थितेः नाम एव कैवल्यम् इति उक्तं कैवल्यम् एवं कृत्वा वयं एतस्य अभ्यासं कृतवन्तः किञ्चित् आरम्भात् एकवारं स्वल्पं शीघ्रं शीघ्रं पुनः संक्षेपेण वदामि इदानीम् एतावत्पर्यन्तम् आरम्भे भवितुं शक्नोति अस्तु योगदर्शने आरम्भे तु योगः समाधि निमित्तं योगः अस्ति योग तु कैवल्यस्य साधनम् अस्ति समाधि भिन्न भिन्न स्तरे अस्ति तत्र उक्ता अपि सविकल्पा निर्विकल्पा सविचारा निर्विचारा निर्विचारस्य वैशारद्यं भवति तदा अग्रिमा स्थितिः आगच्छति सविकल्पा अपि समाधि अस्ति निर्विकल्पा अपि समाधि अस्ति तस्मात् एषा अपि योगः एव अस्ति यस्मिन् स्तरे यः भवति तस्मिन् स्तरे एव सः युक्तः तत्र समाधि स्थितौ भवति योगः इति समाधि एषः विषयः अनन्तरं योगः चित्तवृत्तीनां निरोधः चित्तवृत्तीनां निरोधः वृत्तयः पञ्च सन्ति पञ्चवृत्तीनां निरोधः अस्ति निरोधनिमित्तं तत्र 8 उपायाः सूचिताः सन्ति ते च अभ्यास वैराग्यादारभ्य ध्यान पर्यन्तम् एवं 8 उपायाः ते चित्तवृत्ति निरोध निमित्तं सूचिता सन्ति यदा निरुद्धं चित्तं भवति तदा कीदृशी स्थितिः भवति इति उक्तमस्ति यदा चित्तं निरुद्धम् अस्ति तदा तत्र उपरागः भवति कस्य भवति ग्राह्य विषयस्य उपरागः भवति ग्रहणस्य च उपरागः भवति ग्रहीतुः अपि उपरागः भवति तेन चित्तम् उपरक्तं भवति यथा अभिजातमणि अस्ति तत्र एकः उपरागः अस्ति आगच्छति तथा एव चित्तस्य स्थितिः भवति निरुद्ध चित्तस्य एवं निरुद्ध चित्तस्य उपरागः तथा उक्तः अनन्तरम् उपरागे जाते सति यथा तत्र सर्वेषु वशित्वं भवति सूक्ष्म विषयेषु अपि स्थूल विषयेषु अपि इति सर्वम् उक्तमस्ति तथा च समाधयः उक्ताः सन्ति उपरागः जाता तदा एकाग्रं यदा करोति तदा सविकल्पा निर्विकल्पा सविचारा निर्विचाराः समाधयः उक्ताः सन्ति एतः सर्वाः तु सवीजः समाधयः सन्ति यदा सवीज समाधि सिद्धा भवति तदा निर्विचार या अंतिम स्थिति अस्ति सवीज समाधेः निर्विचारः समाधि निर्विचार समाधि यदा तत्र वैशारद्यं भवति तदा अध्यात्म प्रसादः भवति तेन प्रज्ञा ऋतंभरा भवति ऋतंभरा प्रज्ञा विशेष अर्थवती भवति तेन अन्य संस्काराणां प्रतिबन्धः भवति अन्य संस्काराणां प्रतिबन्धः भवति तर्हि एक एव संस्कारः अवशिष्टः तस्यापि यदा निरोधं कुर्मः तर्हि सर्वनिरोधः भवति तदा निर्वीजः समाधि सिद्धः भवति एतावत् पर्यन्तं समाधि विषये उक्तं पंचवृत्तयः वृत्तीनां निरोधः निरुद्धस्य चित्तस्य समाधयः चतस्रः तदनन्तरं निर्वीजः समाधि पूर्वं तथा द्वितीये पादे साधनपादः साधनपादे अस्ति आरम्भे उक्तं क्रियायोगः
तप स्वाध्याय ईश्वर प्रणिधानानि क्रियायोगः। तेन क्रियायोगः, तो क्रियायोगः अस्ति, तेन कार्यद्वयं फलद्वयम् अस्ति तस्य। एकस्तु समाधि भावना भवति। बैक करोतु, बैक। हाँ, अग्रे। क्रियायोग माध्यमेन समाधि भावना दृढ़ीकरणं भवति, क्लेशानां तनुकरणं भवति। क्लेशाः तनु भवन्ति, एतत् द्वयमस्ति। यदा तनु क्लेशाः, क्लेशानां तनुकरणं, क्लेशाः उक्ताः सन्ति, तेषां विषये उक्तम्। ते प्रतिप्रसवहेयाः, ध्यानहेया वृत्तयः, क्लेशमूलः कर्माशयः। यावत् पर्यन्तं क्लेशाः सन्ति तावत् जाति आयु भोगाः सन्ति, ते तु फला सन्ति, परन्तु यः विवेकी अस्ति सः सर्वत्र दुःखमेव पश्यति तत्रापि। एवं परिणाम ताप संस्कार गुणवृत्ति इत्यादि। अनन्तरं विषय तत्र अत्र चर्चिता हेयं किमस्ति, अनागतं दुःखं हेयं। हेयस्य हेतु किमस्ति, अविद्या। अविद्या एव हेयस्य हेतु अस्ति। अविद्या यदा यावत् पर्यन्तं भवति तावत् पर्यन्तं वयं द्रष्टा दृश्यम् एतयोः संयोगं पश्यामः। तो संयोगः एव हेतु अस्ति, तस्य हेतु तु अविद्या अस्ति। अनन्तरं हानं, तस्य कृते औषधं किं, नाम उपायकः अस्ति। तदा संयोगस्य अभावः भवति, तदा एतत् सर्वं समाप्तं भवति, दुःखानि न भविष्यन्ति। तस्य प्राप्तिनिमित्तं संयोगाभावः कथं भवेत्, कथं स्यात् सः हानोपायः विवेकख्याति माध्यमेन भवति। यदा विवेकख्याति भवति तदा संयोगाभावः भवति, तदा दुःखानां समाप्ति भवति। एवं अनन्तरं वदति संयोगः अस्ति द्रष्टु दृश्ययोः संयोगः। तदा द्रष्टा तो निर्विकारः अस्ति, दृश्य मात्र अस्ति। दृश्यं किम् अस्ति, दृश्यस्य विषये उक्तम् अस्ति, प्रकाश क्रिया स्थितिशीलम् अस्ति, भूतेन्द्रियात्मकम् अस्ति, भोगापवर्गार्थम् अस्ति दृश्यम्। अनन्तरम् एतेषां गुणानां पर्वाणि उक्तानि सन्ति। दृश्यस्यैव गुणानाम् एव सर्वं प्रपञ्चं दृश्यमस्ति। तो एतेषां क्रमशः चत्वारि पर्वाणि उक्तानि सन्ति। अत्र नीलवर्णीयं यत् अस्ति एलिप्स तत्र तो अविशेषः ततः बहिः ज्ञानेन्द्रियाणि मनः कर्मेन्द्रियाणि आकाश वायु अग्नि आप पृथ्वी एतत् सर्वं तु विशेषः। लिङ्गमात्रमस्ति, प्रकृति तु अलिंगम। एते गुणानां पर्वाणि सन्ति। द्रष्टा कीदृशः, दृश्यमात्रः अस्ति, सः शुद्धः अस्ति यद्यपि, तथापि प्रत्ययेन सह अनुपश्य, प्रत्ययेन पश्यति। चित्ते यत् प्रत्यय उत्पन्नं भवति तद पश्यति। द्रष्टुनिमित्तमेव दृश्यस्य अस्तित्वम् अस्ति। तद् दृश्यं कृतार्थं प्रति नष्टं भवति, तथापि अन्य साधारणत्वात् तत् नष्टं न भवति। एवं अष्टांग योगः तस्य उपायः अस्ति। विवेक ख्याति अविप्लवा उपायः अस्ति तस्य अष्टांग योगः। अष्टांग योगस्य वर्णनं बहिरंगं किमस्ति, अन्तरंगं किमस्ति, एतत् सर्वं वयं दृष्टवन्तः। अनन्तरं योगांगानाम् अनुष्ठानात् अशुद्धि क्षयः भवति, ज्ञानदीप्ति भवति, कुत्र पर्यन्तं, विवेक ख्याति पर्यन्तं। विवेक ख्याति माध्यमेन न संयोगस्य अभावः भवति, अविद्या नष्टा भवति, तो दुःखानां निवृत्ति भवति। अनन्तरं योगस्य अंगानां वर्णनं कृतमस्ति। तत्रापि यमः सन्ति, नियमः सन्ति, आसनं, प्राणायाम, प्रत्याहार, धारणा, ध्यान, समाधि इत्यादिकम्। अनन्तरम् एतेषां महत्त्वं वर्णितम् अस्ति। कस्य कस्य किं किं
महत्त्वम् अस्ति, कीदृश अस्ति, प्राणायाम विषये अपि उक्तम् अस्ति। एवं सर्वं तो एतेषां वर्णनं कृतमस्ति। पञ्च प्रत्याहार पर्यन्तं तदा इन्द्रियाणां वश्यता भवति, परमा वश्यता भवति इन्द्रियाणाम्। एतत्तु बहिरङ्गम् उक्तम्। अनन्तरम् अन्तरङ्गं विभूतिपादे वदति देशबन्धः चित्तस्य धारणा ध्यानं समाधि। यदा त्रयम् एकत्र कुर्मः तर्हि संयमः तस्य नाम। तस्य जयात् प्रज्ञायाः लोकः भवति। तस्य योगस्य भूमिषु विनियोगः करणीयः भवति। यस्यां भूमिकायां वयं स्मः तत्र प्रज्ञायाः विनियोगं कुर्मः तदा अग्रिमा भूमिः अस्माकं स्पष्टा भवति। योगः एव अग्रिमा भूमिकां दर्शयति। तदा भाष्यकारः वदति मातृवत् अस्माकं मार्गदर्शनं करोति इति। एतत्तु पूर्वेभ्यः अन्तरङ्गम् अस्ति। अनन्तरं कश्चित् एषः विषयः डॉक्टर संजीव महोदयेन उक्तः अस्ति। यदा त्रयाणां गुणानां परिणमनं भवति मूल प्रकृतौ तेषां परिणमनं तु सदृश परिणामः भवति। परस्परमेव परिणमनम् अस्ति तत्र। तत्सर्वं बहिः न दृश्यते। तेषां बाह्य परिणामः तु अस्माकं यदा अस्ति प्रथमः विषम परिणामः अस्ति महत् रूपेण। तर्हि महत् एव अस्माकं व्यष्टि चित्तमस्ति वा बुद्धि अस्ति। तो तत् महत्त्वं तत्र सत्त्वस्य प्राधान्यम् अस्ति, तमसः रजसः च उपस्थितिः अस्ति। एवं तदेव चित्तरूपेण अस्ति एकम्। अनन्तरं तस्य एव परिणामम् अहङ्कार रूपेण। अहङ्कारस्य तु पञ्चतन्मात्राणि, अथ 10 इन्द्रियाणि, मनः, अनन्तरं तन्मात्राणां परिणमनं स्थूलभूतरूपेण भवति। इदानीं परिणामः तु साङ्ख्यशास्त्रस्य योगशास्त्रस्य विशिष्टः कश्चित् पारिभाषिकशब्दः इति प्रतीयते। यदा तु महतः परिणमनम् एक प्रकारेण तु जातम् अस्ति अहङ्काररूपेण। द्वितीयमस्ति चित्तरूपेण यथा महत्त्वम् अस्ति अस्माकं, तदा चित्तस्य अपि अन्तः परिणामाः भवन्ति, परिवर्तनं भवति। तो अन्यत् वस्तूनामपि जडजगतः अपि परिणमनं भवति। तत्र किञ्चित् भिन्नरूपेण अपि वयम् एवं वक्तुं शक्नुमः। यथा धर्मपरिणामः भवति, लक्षणपरिणामः भवति, अवस्थापरिणामः भवति। धर्मपरिणामः नाम यथा दुग्धस्य दधिरूपेण परिणमनं जातं। दुग्धम् अस्ति, तस्य दधिरूपं जातं। दुग्धस्य धर्मः पृथक् अस्ति, दध्ना धर्मः पृथक् दृश्यते, परन्तु तत्र मूलतत्त्वम् एकमेव अस्ति। तदा धर्मपरिणामः एषः अस्ति। लक्षणपरिणामः पाषाणस्य प्रतिमारूपेण परिणमनम् अस्ति। पाषाणः स एव अस्ति, प्रतिमा अपि पाषाणः एव अस्ति, परन्तु तत्र प्रतिमालक्षणानां प्रकटीकरणं जातम् अस्ति। तस्मात् लक्षणपरिणामः एषः अस्ति। अवस्थापरिणामः अस्ति, बालकस्य वृद्धत्वं भवति, लक्षण अवस्थापरिणामः अस्ति। तादृश तत्र महाभूतेषु धर्मपरिणामः दृश्यते, लक्षणपरिणामः दृश्यते, अवस्थापरिणामः दृश्यते। परन्तु चित्तस्य तु एतादृशपरिणामः तु लक्षयितुं न शक्यन्ते। कथम् एतेषां चित्तस्य तु तत्र कथं प्रतीतिः भवेत्, चित्तस्य कीदृशः परिणामः भवति। तदा चित्तस्य परिणामः तु अस्ति निरोधपरिणामः। यदा निरुद्धं भवति, व्युत्थानसंस्काराः यदा न्यूना भवन्ति, अविभवं प्राप्नुवन्ति, निरोधसंस्काराः प्रबलाः भवन्ति, प्रादुर्भावः भवति तेषां, तदा चित्तस्य एषः निरोधपरिणामः भवति। तत्र किञ्चित् परिणमनं भवति चित्तस्य। चित्तस्य मूलं तु तदेव अस्ति, सत्त्वं रजस्तमस्, परन्तु तत्र एतादृशः परिणामः भवति। अनन्तरं द्वितीय उक्ता समाधिपरिणामः भवति। तदा सर्वार्थता या अस्ति, निरुद्धचित्तस्य तु सर्वार्थता उक्ता अस्ति। तत्र सर्वम् उपरक्तं भवति, ग्राह्यं ग्रहणं ग्रहीता एतत् सर्वं तत्र सर्वार्थता आगता।
तस्य यदा एकाग्रतां प्रति नयनं भवति तदा तस्य एषः समाधि परिणामः अस्ति। चित्तस्य सर्वार्थतायाः अभिभवः भवति, एकाग्रतायाः उदयः भवति, सर्वार्थतायाः क्षयः भवति। अनन्तरम् एकाग्रता परिणामः तत्र आगतः। यदा एकाग्रतायाः स्थितिः आगता तदा एकाग्रता निरन्तररूपेण उन्नता भवति, निरन्तर्यं भवति एकाग्रतायाः। तदा तुल्यप्रत्ययाः भवन्ति, तत्र तेषां क्षयः भवति, उदयः भवति, क्षयः भवति, उदयः भवति। एष एव क्रमः निरन्तर्येण प्रचलति, तस्य नाम एकाग्रता परिणामः। एवं चित्तस्य परिणामः तथा च महाभूतानां परिणामः, इन्द्रियाणां च परिणामः पृथक् पृथक् क्रमेण उक्ता सन्ति। तेषु तु धर्मलक्षण अवस्था, एतेषु निरोध समाधि एकाग्रता परिणाम चित्तस्य एवं उक्तं। परिणाम विषये परिणाम विषये उक्तम् अस्ति, तस्य कारणम् अस्ति एतेषां कारणतः एव वस्तूनां वयं तत्र विभूतिपादे यति किमपि उक्तम् अस्ति तस्य विज्ञानं तु एतदेव अस्ति। यत् महाभूतानाम् इन्द्रियाणां परिणाम विषये यदा संयमः भवति अथ चित्तस्य परिणाम विषये संयमः भवति तदा बहवः अंशाः स्पष्टाः भवन्ति। एवं तो अनन्तरं विभूतिपादे सर्वं विभूतीनां वर्णनं कृतमस्ति। कस्मात् किं भवति तदा उक्तमस्ति एतत् सर्वं तु प्रातिभज्ञानात् सर्वं भवति, सर्वविध विभूतीनां प्रकटीकरणं भवति। एवं परन्तु अनन्तरं तत्र वदति ते समाधौ उपसर्गाः व्युत्थाने सिद्धया। व्युत्थान काले याः सिद्धया सन्ति ते तु समाधि निमित्तम् उपसर्गा एव विघ्न रूपा एव सन्ति। एवं तथापि अन्यत् अन्यत् अपि उक्तम्। अणिमादि प्रादुर्भावः अस्ति। एवं सिद्धिनां विषये चर्चा कृता अस्ति। यदा सत्वपुरुष अन्यता ख्याति मात्रं भवति तदा सर्वज्ञातृत्वं भवति, तेनापि वैराग्यं भवति, तदा कैवल्यस्य प्राप्ति भवति। एवं अनन्तरं कैवल्यपादे सिद्धयाः सन्ति, पंचविध कारणैः भवन्ति। तत्रापि यदा समाधिजा सिद्धि भवति तस्याम् अवस्थायाम् अस्माकं चित्तम् अनाशयं भवति। अन्यस्मिन् समये योगिनः विहाय अन्येषां तु त्रिविध कर्माणि सन्ति। कर्मणां वासनाः सन्ति, वासनानां कारणतः फलमस्ति विपाकः, जात्यायु भोगाः सन्ति। तेन वासनानां निरन्तररूपेण तत्र प्रवाहः प्रचलति, अनादिवत् अस्ति। तत्र वासनानाम् आश्रयः अस्ति चित्तम्। यदा आश्रयस्य समापनं भवति तर्हि वासनाः अपि समाप्ताः भवन्ति। अनन्तरं चित्तस्य तथा च आत्मनः दृश्यस्य भेदः दर्शितः अस्ति। तथा च यदा धर्ममेघ समाधि भवति तदा सर्वविध क्लेश कर्म निवृत्ति भवति, तेन अस्माकं कैवल्यं प्रति गमनं भवति। एतत् सर्वम् उक्तमस्ति। द्वित्रा बिन्दवः किञ्चित् वक्तव्याः सन्ति अत्र। आत्मभावना आत्मभाव भावना विनिवृत्ति भवति कीदृशस्य यदा समाधि द्वारा तादृशी स्थिति आगच्छति ततः विवेक ख्याति भवति, निरंतर रूपेण भवति। विवेक ख्यातितः धर्ममेघ समाधि भवति, धर्ममेघ समाधितः क्लेश कर्म निवृत्ति भवति, क्लेश कर्म निवृत्ति भवति। गुणानां परिणाम क्रमः समाप्तः भवति। क्लेशः समाप्तः, कर्माणि नूतनानि न सन्ति, तस्मात् गुणानां परिणाम क्रमः समाप्तः। परिणाम क्रमः कुत्र समाप्तः? लोकेन समाप्तः। वही तो अन्य साधारणत्वात् अस्ति एव, अस्माकं चित्ते ये परिणाम क्रमः सा तु समाप्ता।
परिणाम क्रमः समाप्तः तदा गुणानां प्रतिप्रसवः स्वस्य कारणे ते प्रतिगतः गुणः नाम महत्ति तत्र प्रकृतौ विलीना जाता तेन चितिशक्तेः स्वरूप प्रतिष्ठा भवति तस्य नामेव कैवल्यं गुणानां प्रतिप्रसवः चितिशक्ति स्वरूपे प्रतिष्ठिता स्थिति कैवल्य स्थिति आगता इति कैवल्यम् एषा कश्चित् विषया अत्र लिखितमस्ति अस्माकं चित्तस्य स्थिति कीदृशी अस्ति प्रकाश क्रिया स्थिति शीलम् अस्ति चित्तं तत्र त्रयः गुणाः सन्ति सत्त्वगुणस्य धर्मः प्रकाशः रजोगुणस्य क्रिया तथा च तमोगुणस्य स्थिति गत शताब्दे आरंभे एव शताब्देः आरंभे एकः कश्चित् महान् वैज्ञानिकः सः एकं सूत्रं दत्तवान् तत्र E समानं भवति M गुणितं C वर्गमूलं न C वर्गः वर्गमूलं नहीं E तत्र दर्शयति ऊर्जाम् M दर्शयति पदार्थं मैटर C दर्शयति प्रकाशस्य वेगं वेलोसिटी ऑफ लाइट तस्य वर्गः एष वदति पदार्थस्य ऊर्जा रूपेण परिवर्तनं शक्यं यदा भवति तादृशं तंत्रं विकसितं भवति तदा कियती ऊर्जा निर्मिता भवति तस्य सूत्रमस्ति यदा तस्य कस्यचित् कणस्य प्रकाश वेगस्य वर्गेण गुणनं कुर्मः यस्य ऊर्जा निर्मिता भवति तर्हि तावता प्रमाणेन ऊर्जा निर्मिता भवति इदानीं वयं तु सामान्य ऊर्जां पश्यामः सामान्य ऊर्जां यथा काष्ठानाम् एका भारा अस्ति तस्य ज्वालनं कृतं तेन काचित् ऊर्जा सा ऊर्जा न तत्र काष्ठानां केवलं स्वरूप परिवर्तनं जातमस्ति पदार्थस्य ऊर्जा रूपेण परिवर्तनं न जातमस्ति स्वरूप परिवर्तनं जातमस्ति तस्मिन् स्वरूपे स्थातुं यावती ऊर्जा अपेक्षिता आसीत् सा तु एतस्याः ऊर्जायाः अपेक्षा तु कणमात्रमस्ति यदा परमाणु प्रक्रिया भवति तदा एतावता प्रमाणेन महता प्रमाणेन ऊर्जा निःसृता भवति परमाणु बम रूपेण एषा ऊर्जा निःसृता भवति यदा तस्य नियन्त्रणं भवति तदा विद्युत् परमाणु विद्युत् इत्यादि स्थाने विद्युत् निर्माणं भवति तदा एतादृशी ऊर्जा नियन्त्रिता ऊर्जा भवति तेन महत् कार्यं भवति एषापि कश्चित् चिन्तनस्य विषयः अस्ति यत् सांख्यं योगम् एतं विषयम् अपि सूचयति बाह्य जगति अपि एतस्य स्थिति अस्ति परमाणु ऊर्जा रूपेण अस्माकं चित्तस्य अपि एषा स्थिति अस्ति बहुवारं योग विषये वयं केवलं वर्णनं शृणुमः तथा विभूतीनां विषये यत् लिखितमस्ति अस्माकं विश्वासः न भवति कदाचित् केचन चमत्काराः श्रूयन्ते तो किम् एतत् सर्वं यदि शक्यं भवति योग माध्यमेन तर्हि अस्माकं चित्ते एतादृशं परिवर्तनं भवति वा एवं त्रिविध रूपम् एतस्य स्थितम् अस्ति प्रकाशानाम् ऊर्जा क्रियाणां गति अस्ति तत्र वेगः अस्ति स्थिति नाम पदार्थस्य स्थिति रूपेण अस्ति नाम कण रूपेण वक्तुं शक्नुमः स्थिति रूपेण अस्ति तत्र वेगः नास्ति क्रिया नास्ति तस्मात् प्रकाशः नास्ति इदानीं स्थितेः वयं प्रकाश रूपेण परिणमनं कर्तुं शक्नुमः इति वदति योगशास्त्रम् तथैव प्रकाशस्य स्थितिरूपेण परिणमनं भवति इति वदति सांख्यशास्त्रम् तस्य अस्माकं पार्श्वे तन्त्रं नास्ति प्रकाशस्य स्थितिरूपेण परिणमनस्य तन्त्रं नास्ति तत्तु सदृश परिणामाः यदा भवन्ति तत्रैव भवन्ति अस्माकं तत् तन्त्रं ज्ञातं नास्ति
योगतन्त्रं स्थितेः प्रकाशरूपेण परिवर्तनस्य किञ्चित् तन्त्रम् अस्ति इति भाति। तस्मात् एतादृशं चिन्तनं विस्तृतं महत् चिन्तनम् अस्माकं ऋषिभिः कृतमस्ति। तो अस्माकं तु शाब्दिकं रटनं कुर्मः यथा शुकवत् अस्ति तादृशी स्थितिः। तो भवतां सर्वेषाम् इदानीं धन्यवादं ज्ञापयामि। यथा भवतां कारणतः सर्वेषां कारणतः अवसरं ये भवन्तः दत्तवन्तः तेन योगदर्शनस्य एका आवृत्तिः पूर्णा। अन्यत् मत्कृते किमपि वक्तव्यं चेत् अहं सिद्धः अस्मि।